ॐ श्रीगणेशाय नमः। अथ श्रीपुत्रप्राप्तिकरं श्रीमहालक्ष्मी स्तोत्र। एवं प्रदोषस्तोत्र। अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्। तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्यो विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव
पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु। अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लखी शतमखो वेणुं दधत्पद्मजस् तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्
गन्धर्वयक्षपतगोरगसिद्धसाध्यो विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु। अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्
तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्यो विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु अथ श्रीप्रदोषस्तोत्राष्टका सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री
गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये भजन्ति सर्वे वाग्देवी धृतवल्लखी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्यो विद्याधरामरवराप्सरसां गणाश्च येन्ने त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु। अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः
ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लखी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्यो विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः
सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस् तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ने न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं
श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोषस्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तुः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य, कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्री, गौरीं निवेश्य कनकाच्चितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो, वेणुं दधत्पद्मजस्। तालो निद्रकरो रमा भगवती, गेयप्रयोगान्विता। विष्णोः सान्द्रमृदङ्गवादनपटुर्, देवाः समन्तात्स्थिताः। सेवन्ते तमनुप्रदोषसमये, देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवराप्सरसां गणाश्च। येन्ने त्रिलोकनिलया सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन्महेशे विधिनेज्यमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः, प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। श्रीशाम्ब सदाशिवार्पणमस्तु। अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। व्यक्ताव्यक्तस्वरूपेण कृष्णं व्याप्य व्यवस्थितां, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां, श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भुक्तिं मुक्तिं च या दातुं
संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्रीप्रदोष स्तोत्राष्टका। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तुः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरीं निवेश्य कनकाच्चितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस् तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात्स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन्महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् श्रीसाम्ब सदाशिवार्पणमस्तु।